ओम हनु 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 हनुमते नमः। आज आप दिव्य हनुमत और सहस्त्र नाम स्तोत्र श्रवण करने जा रहे हैं। हनुमान जी महाराज की विशेष कृपा की प्राप्ति के लिए यह स्तोत्र विशेष ही माना जाता है। इस स्तोत्र का जो व्यक्ति श्रद्धा भावना से पाठ करता है या इस स्तोत्र को श्रवण करता है, उसके जीवन से समस्त प्रकार की नकारात्मक बाधाएं दूर होती हैं, दारिद्रता का नाश होता है, शत्रुओं के ऊपर विजय की प्राप्ति होती है, रोग बाधा, ग्रह बाधा, शत्रु बाधाएं समाप्त हो जाती हैं। हनुमान जी महाराज का यह दिव्य सहस्त्र नाम स्तोत्र नित्य प्रतिदिन श्रवण करने का हमें प्रयास करना चाहिए, जो कि खासकर शनि बाधा से पीड़ित है या कुंडली दोष से पीड़ित है। ऐसा करने से हनुमान जी महाराज की कृपा से समस्त प्रकार की बाधाएं दूर हो जाती हैं। सुनते रहिए दिव्य हनुमत सहस्त्र नाम स्तोत्र और हनुमान जी महाराज का ध्यान करिए। निश्चित ही मानिए कि हनुमान जी महाराज की कृपा से आपके जीवन में परिवर्तन आएगा, समस्त प्रकार की विघ्न विपत्ति बाधाएं दूर हो जाएंगी। श्री हनुमते नमः। श्री हनुमत सहस्रनाम स्तोत्रम ध्यानम अतुलित बलधामम हेमशैलाभदेहम धनुजवन कृशानुम ज्ञानिनामग्रगण्यम सकलगुणनिधानम वानराणामधीशं रघुपति प्रिय भक्तं वात जातं नमामि। श्रीरामचन्द्र उवाच हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नघो जरः मृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः हिङ्गाक्षो वरदो वाग्मी सीता शोकविनाशनः शिवः शरवः परो व्यक्तो व्यक्ता व्यक्तो रसाधः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् देवो विश्वहेतुर्निरामयः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः विश्वम्भरो विश्वमूर्ति विश्वाकारोऽथ विश्वपः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वहरो रविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः लवङ्गमः कपिश्रेष्ठो ज्येष्ठो वैद्यो वनेचरः बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाह्यजः अञ्जनाशूनुरव्यग्रो ग्रामख्यातो धराधरः भूर्भुवः स्वरमहर्लोको जनलोकस्तपोव्ययः सत्यमोङ्कारकं यश्च प्रणवो व्यापको मलः शिवधर्म प्रतिष्ठाता रामेष्टः फाल्गुनप्रियः गोष्पदीकृतवारीशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासः दिवाकरशमप्रभः देवोद्यानविहारी च देवता भयभञ्जनः भक्तोदयो भक्तलब्धो भक्तपालन तत्परः द्रोणहर्ता शक्तिनेता शक्तिराक्षसमारकः अश्वघ्नो रामदूतश्च साकिनी जीवहारकः बुभुकारहतारातिर्गर्व पर्वतमर्दनः हेतुस्त्वहेतुः प्रांशुश्च विश्वभर्ता जगद्गुरुः जगन्नेता जगन्नाथो जगदीशो जनेश्वरः जगद्धितो हरिः श्रीशो गरुडस्मय भञ्जनः पार्थध्वजो वायुपुत्रो मितपुच्छो मितविक्रमः ब्रह्मपुच्छा परब्रह्मो पुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी तपनश्च सदा शिवः सन्नतिः सद्गतिर्भुक्तिर्मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीपदः शिवः भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः उदधिक्रमणो देवः संसारभयनाशनः वार्धिबन्धनकृद्विश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रीभुवनेश्वरः श्रीरामरूपः कृष्णस्तु लङ्काप्रासादभञ्जकः कृष्णः कृष्णस्तुता शान्तः शान्त
गुणातीतो विश्वपावनः विश्वभोक्तात्मारघ्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलीमालीलाङ्गूलाहत राक्षसः शमीरतनुजो वीरो वीरतारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तिनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावन पावनः देवेशो जितमारोथो रामभक्तिविधायकः ध्याता ध्येयो लयः साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिप्पलाश्रयसिद्धिदः सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः लङ्केशनिधनस्थायी लङ्कादाहकैश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपिशः पुण्य राशिर्द्वादशराशिगः शरवाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामधेयो ऋषिकेशो विष्णुभक्तो जटीबली देवारिदर्पः होता धाता कर्ता जगत्प्रभु नगरग्रामपालश्च शुद्धो बुद्धो निरत्रपः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकी धनशोकोत्थापहरता परात्परः वाङ्मयः सदसद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलोन्नेता पुच्छलङ्काविदायकः पुच्छबध्यातु धानो यातु धान रिपुप्रियः छायापहारी भूतेषु लोकेशः सद्गतिप्रदः लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः भक्तानुकम्पी विश्वेशः पुरुहूतः पुरन्दरः क्रोधहर्ता तमोहर्ता भक्ता भयवरप्रदः अग्निर्विभावसुर्भास्वान् यमो निर्ऋतेरेव च वरुणो वायुगतिमान् वायुः कुबेरईश्वरः रविश्चन्द्रः कुजः सौम्यो गुरुः काव्यासनैश्चरः राहु केतुर्मरुद्धो ताता हरता समीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वदाहविः कव्यम् अव्यवाह्य प्रकाशकः स्वप्रकाशो महावीरो लघुरुर्जितविक्रमः उड्डीनोड्डीने गतिमान् सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपापमा निष्कलङ्कोऽथ महान् महदहङ्कृतिः कम्बायुः पृथिवी चापो वह्निर्दिक्पालेव च क्षेत्रज्ञः क्षेत्रहरता च पल्वलीकृतसागरः हिरण्यमयः पुराणश्च खेचरो भूचरो मरः हिरण्यगर्भः श्रोत्रात्मा राजराजो विशाम्पतिः वेदान्तवेद्योद्गीतो वेदवेदाङ्गपारगः प्रतिग्रामस्थितः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिकल्पे पादपः चिन्तामणिर्गुणनिधिः प्रजाधारो ह्यनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मान् सर्वरीपतिः किलकिलारावसन्त्रस्त भूतप्रेतपिशाचकः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपः परं ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिरनाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कर्मा बृहद्यशः बृहद्धनुर्बृहत्पादो बृहन्मूर्ध्रा
बृहत्स्वन बृहत्कर्णो बृहन्नाशो बृहद्बाहुर्बृहत्तनुः बृहज्जानुर्बृहत्कार्यो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहल्लोकफलप्रदः बृहच्छक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वरः बृहल्लोकनुतो द्रष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचल संश्रयः उत्तरासास्थितः श्रीदो दिव्यौषधिवशः खगः शाखामृगः कपीन्द्रोऽथ पुराण श्रुतिचञ्चुरः चतुर्ब्राह्मणो योगी योगगम्यः परावरः अनादिनिधनो व्यासो वैकुण्ठ पृथिवीपतिः अपराजितो जितारातिः सदानन्दो दयायुतः गोपालो गोपतिर्गोप्ता कलिकालपराशरः मनोवेगी सदा योगी संसारभयनाशन तत्त्वदातात तत्त्वज्ञ तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो भक्तिराजो जयप्रदः प्रलयो मितमायश्च मायातीतो विमत्सरः मायाभर्जितरक्षाश्च मायानिर्मितविष्टपः मायाश्रयश्च निर्लेपो मायानिर्वर्तकः सुखं सुखी सुखप्रदो नागो महेशकृतसंस्तवः महेश्वरः सत्यसन्धः सरभः कलिपावनः सहस्रकन्धर बलविध्वंसन विचक्षणः सहस्रबाहु सहजो दुबाहुर्दुभुजो मरः चतुर्भुजो दशभुजो हयग्रीवः खगाननः कपिवक्त्रः कपिपतिर्नरसिंहो महाद्युति भीषणो भावगो वन्द्यो वराहो बाहुरूपे द्रिक लक्ष्मण प्राणदाता च पराजित दशानन पारिजात निवासी च बटुर्वचन कोविदः सुरसास्य विनिर्मुक्तः सिंहिका प्राणहारकः लङ्कालङ्कार विध्वंसी वृषदंसक रूप धृको रात्रि संचार कुशलो रात्रिं चरे ग्रहाग्निदः किंकरान्तकरो जम्बू मालिहन्तोग्ररूप धृ आकाशचारी हरिगो मेघनादरणोत्सुतः मेघगम्भीरनिनदो महारावणकुलान्तकः कालनेमि प्राणहारी मकरीशापमोक्षदः रसोरसज्ञः सम्मान रूपं चक्षुः श्रुतिर्वचः घ्राणो गन्धस्पर्शनं च स्पर्शोऽहङ्कारमानगः नेति नेतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासा कविराङ्गिरा रघुर्वसिष्ठश्च वनो नारदस्तुम्बुरो मलः विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रितास्वरः राजेन्द्रो भूपतिरुण्डमाली संसार सारथिः नित्यसम्पूर्णकामश्च भक्तकाम भृगुत्तमः गणपः केशवो भ्राता पिता माता च मारुतिः सहस्रमूर्धानेकाश्यः सहस्राक्षः सहस्रपा कामजित् कामदहना कामः कामफलप्रदः मुद्रापहरीरक्षोघ्नः क्षितिभारहरो बलः नखदंष्ट्रायुधो विष्णुर्भक्ताभयवरप्रदः दर्पः दर्पदो दंष्ट्रा शतमूर्तिरमूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्रिधिदः महाकारो महायोगी महातेजा महद्युति महाशनो महानादो महामन्त्रो महामतिः महागमो महोदारो महादेवात्मको विभो रौद्रकर्मः कूरकर्मः रत्ननाभाकृतागमः अम्बोधिलङ्घनः सिंहः सत्यधर्मप्रमोदनः जितामित्रो जयः सोमो विजयो वायुनन्दनः जीवदाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः सिद्धार्थः सिद्धिदः सिद्धे सङ्कल्पः सिद्धहेतुकः सप्तपातालचरणः सप्तर्षिर्गणवन्दितः ताधिर्लङ्घनो वीरः सप्तदीपोरुमण्डलः सप्ताङ्गराज्यसुखदः सप्तमातृनिषेवितः सप्तस्वरलोकमुकुटः सप्तहोताश्वराश्रयः सप्तच्छन्दो निधिः सप्तच्छन्दा सप्तजनाश्रयः सप्तसामोपदगीतश्च सप्तपातालसंश्रयः मेधादः कीर्तिदः शोकोः
पापहारी दौर्भाग्यनाशनः सर्वरक्षाकरो गर्भो दोषः पुत्रपौत्रदः प्रतिवादिमुखस्तम्भो रुष्टाचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथ महेश्वरः मेखली कवची खड्गी भ्राजिष्णुर्जिष्णुसारथिः बह्योजन विस्तीर्ण उच्छः पुच्छहतासुरः दुष्टग्रहनिहन्ता च पिशाचग्रहघातकः बालग्रहविनाशी च धर्मनेता कृपाकर उग्रकृत्यश्चोग्रवेगो उग्रनेत्रः शतक्रतुः शतमन्यूनुतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यग्रो रक्षो विनाशकः रक्षोऽग्निदाहो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवन हेतुश्च मेघश्यामः परात्मकः शमीरतनयो योद्धा नृत्यविद्या विशारदः अमोघो मोघदृष्टिश्च इष्टदोरिष्टनाशनः अर्थो नर्थापहारी च समर्थो रामसेवकः आर्थी वन्द्यो शुरारातिः पुण्डरीकाक्षायात्मभूः शङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्या सेतुकृद्रामसारथि आनन्दः परमानन्दो मत्स्यः कूर्मो निराश्रयः वाराहो नरसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरि नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः शुराध्यक्षो विश्रामो जगतीपति जगन्नाथ कपीसश्च सर्ववासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखदारितरच्छाश्च नखयुद्धविशारदः कुशलः सुधनाशेषो वासुकिस्तक्षकस्तथा स्वर्णवर्णो बलाढ्यश्च उरुजेता घनाशनः कैवल्यरूपः कैवल्यो गरुणः पन्नगोरगः किलकिलेरावहतारातिर्गर्भपर्वतभेदनः वज्राङ्गो वज्रदन्तश्च भक्तवज्रे निवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तनपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्यचञ्चलः स्वस्तिमान् स्वस्तिदो दुःख शातनः पवनात्मजः पावनः पवनः कान्तो भक्तगः सहनो बलि मेघनाद रिपुरमेघनाद संहतराक्षसः क्षरो क्षरो विनीतात्मा वानरेशः शतां गतिः श्रीकण्ठः शितिकण्ठश्च सहाया सहनायकः स्थूलस्त्वा नाडुर्भर्गो दिव्यः संसृतिनाशनः अध्यात्मविद्यासारश्च यध्यात्मकुशलाः सुधीः अकल्मषः सत्यहेतु सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः शुभः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपधृक् मैनाकवन्दितः सूक्ष्मदर्शनो विजयोज्जयान्तदिक्मण्डलो रुद्रः प्रकटीकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा ह्रस्वनाशो ब्रकोदरः लम्बाष्टः कुण्डली चित्रमाली योगविदाम्बर विपश्चित्कवीरानन्द विग्रहो नल्पशासनः फाल्गुनीशूनुरव्यग्रो योगात्मा योगतत्पर योगविद्योगकर्ता च योगयोनिर्दिगम्बरः कारादिकारान्त वर्णनिर्मितविग्रहः उलूखलमुखः सिद्धसंस्तुतः प्रमथेश्वरः श्लिष्टजङ्घः श्लिष्टजानुः श्रेष्ठपाणिः शिखाधरः सुशर्मामितशर्मा च नारायणपरायणः जिष्णुर्भविष्णुरोचिष्णुरशिष्णुः स्थाणुरेव च हरिरुद्रानुषेकोऽथ कम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वीतरागस्तुतिप्रियः नागकन्या भयध्वंसी रुक्मवर्णः कपालभृत् अनाकुलो भवोपायो न पायो वेदपारगः अक्षरः पुरुषो लोको नाथरिक्ष प्रभुर्दृढः अष्टाङ्गयोगफलभुक् सत्यसन्धः पुरुष्टुतः शंसानस्थाननिलयः प्रेतविद्रावणाक्ष
क्षमः पञ्चाक्षर परः पञ्च मातृको रञ्जनध्वजः योगिनी वृन्दवन्द्यश्रीः शत्रुघ्नोऽनन्त विक्रम ब्रह्मचारीन्द्रिय रिपुर्धृतदण्डो दशात्मक अप्रपञ्चः सदाचारः शूरसेना विदारकः वृद्धा प्रमोदयानन्द सप्तदीपपतिन्धरः नवद्वारपुराधारः प्रत्यग्रह सामगायकः षट्चक्रधाम स्वरलोकाभय कृन्मानदो मद सर्ववस्यकरः शक्तिरनन्तोऽनन्तमङ्गलः अष्टमूर्तिर्नयोपेतो विरूपः सुरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्चामेखली डमरुप्रियः लौहाङ्गः सर्वविद्धन्विखण्डलः सर्वेश्वरः फलभुक्फलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोऽर्थदः पञ्चविंशतितत्त्वज्ञो ब्रह्मतत्त्वरः त्रिमार्गे वसतिर्भीम सर्वदुःखनिबर्हणः ऊर्जस्वान्निष्कलः शूली मौलिर्गर्जन्निशाचरः रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषण वनमाली शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कपिः शाकनी डाकनी यक्ष रक्षो भूतप्रभञ्जकः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तः प्लवङ्गः चतुर्नवति मन्त्रज्ञः औलस्त्या बलदर्पः सर्वलक्ष्मीप्रदः श्रीमान्नङ्गदप्रियैडिता स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रितो रुद्रश्च कामधुक् इति मन्त्रमहार्णवे पूर्वखण्डे नवम तरङ्गे श्रीरामकृतं श्रीहनुमत्सहस्रनामस्तोत्रं सम्पूर्णम् ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः ॐ हनु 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 हनुमते नमः।